देवीनारायणीयम् दशकम् 27 शताक्षी अवतारः। दैत्यपुरा कश्चन दुर्गमाख्यः प्रसादितात् पद्मभवात् तपोभिः अवैदिकम् वैदिकमप्यगृह्णान् मन्त्रम् समस्तम् दिवि षड्जयैषि वेदे गृहीते दितिजेन विप्राः श्रुतिस्थिरा विस्मृतवेदमन्त्राः सान्ध्यानि कर्माण्यपि नैव चक्रुः श्रुतिस्त्ववेदाध्ययना बभूव हृतेषु मन्त्रेषु अखिलेषु पूजा यज्ञादिभूमौ न कृतम् मनुष्यैः सुरा अशक्तास्तदलाभखिन्ना दैत्येन युद्धे बलिना जिताश्च त्वक्त्वा दिवं ते गिरिगह्वरेषु निलीय वर्षाणि बहूनि निन्युः वृष्टेरभावा धरणी च शुष्क जलाशयातर्षनिपीडिताभूत् सर्वे तृषार्ताश्च हिमाद्रिमेत्य त्वां ध्यानपूजान्नुतिभिर्भजन्तः प्रसादयामा सुरनेककोटि ब्रह्माण्डकर्त्रीम् अखिलार्तिहन्त्रीम् दृष्टा दयार्द्राक्षिशता त्वमेभिः कृपाश्रुवर्षैर्नवरात्रमुर्व्याम् जलाशयान् पूर्णजलांश्चकर्थ जनाशताक्षीत्यभिधाम् ददुस्ते क्षुत्पीडितानाम् च चराचराणाम् सर्वत्र नानाविधमन्नमिष्टम् स्वादूनि मूलानि फलानि चादाः शाकम्भरीति प्रतिता ततो भूः दैत्यस्तु विज्ञाय समस्तमस्त्र शस्त्रैः ससैन्य प्रहरन् वपुस्ते रणाङ्गणे सायकविद्धगात्रः सशब्दमुर्व्याम् तरुवत्पपात स चासुरात्मा खलु वेदमन्त्रान् चिरम् पटंस्त्वाम् अभिवीक्षमाणः गतायुरावेश्य परात्मने त्वयि अवापमुक्तिम् मिषताम् सुराणाम् वेदान् हृतानब्ज भवानने त्वम् पुनश्च निक्षेप्य जगत्सुरक्षाम् कृत्वानुता देव गणैर्नरैश्च तुष्टातिरो भूकरुणार्द्रनेत्रा भक्तस्य वै दुर्गतिनाशिनी त्वम् सुखप्रदा दुर्गमहन्त्री मातः दुर्गेति नाम्ना विदिता च लोके विचित्ररूपास्तव देवि लीलाः कोऽप्यस्ति चित्ते मम दुर्गमोऽयम् ज्ञातस्त्वया नैव मया तु देवी यः सन्ततम् द्रुह्यति मे तमाशु संहृत्य माम् रक्ष नमो नमस्ते श्रीमात्रे नमः।